पञ्चभूतानि अगमखिलं जगत् वेदोऽहमवेदोऽहम् विद्याहमविद्याहम् अजाहमनजाहम् अधश्चोर्ध्वं च तिर्यक्षाहम् अहं रुद्रेभिर्वसुभिश्चरामि अहमादित्यैरुत विश्वदेवैः अहं मित्रावरुणा उभोभिवर्मि अहमिन्द्राग्नी अहमश्विना उभौ अहं सोमं त्वट्टारं पूषणं भगं दधामि अहं विष्णुमुरुक्रमं ब्रह्माणमुत प्रजापतिं दधामि अहं दधामि द्रविणं भविष्पते सुप्राव्ये यजमानाय सुन्वते अहं राष्ट्रे सङ्गमनी वसूनां चिकुदुषे प्रथमा यज्ञानाम् अहं सुवे पितरमस्य मूर्धन् मम योनिरस्वा अन्तः समुद्रे य एवं वेद स देवी।